ప్రపాతు సర్వం యద్భూతం యచ్చ భవ్యం ఏదాహమేతం పురుషం మహాంతం
वर्णं तमसः परस्तातु तमेवं विद्वानं हृदयः भवति नान्यः पन्ता परमिच्छन्ति वेदसः यो देवेभ्यो आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदकुर्वन् दैवं ब्राह्मणो विज्ञातु तस्य देवा असन्वसे ऋचदे लक्ष्मी च पत्नौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्मिनौ व्याप्तम् इष्टं मनिषाना अमुं मनिषाना सर्वं मनिषाना ॐ लक्षं यो रा भूमहे Yeah.
Thank you.